सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कीदृशी उदारता! स्वातन्त्र्यसङ्ग्रामकार्याय धनं सङ्ग्रहीतुं गान्धीवर्यः सर्वेषु अपि ग्रामेषु अटति स्म। तेषु दिनेषु उत्कलराज्ये प्रवृत्ता घटना एषा। एकदा महात्मा गान्धीवर्यः सभायाम् उपविश्य प्रवचनम् अकरोत्। देशभक्तिम् उपादिशत् च। प्रवचनस्य अनन्तरं जनसम्मर्दे न्यूने जाते काचित् निर्धना वृद्धा गान्धीवर्यं द्रष्टुम् अग्रे आगता। तस्याः केशाः धौताः आसन्, त्वग् जर्जरीभूता, कटिस्थानं च नम्रीभूता। एवं सा जीर्णशीर्णावस्थया युक्ता भिक्षुकी इव दृश्यमाना सा स्वयंसेवकैः निवारिता। तथापि कथमपि प्रयासेन सा अग्रे गता एव। अहं गान्धीवर्यस्य दर्शनं कर्तुम् इच्छामि इति वदन्ती सा अग्रे अगच्छत्। गान्धीवर्यम् उपसर्प्य तदीयौ पादौ स्पृष्ट्वा भक्त्या नमस्कृत्य कटिस्थेन जीर्णवसनेन ग्रन्थीकृत्य संरक्षिताम् एकां कपर्दिकां निष्कास्य तस्य पादयोः समीपे संस्थाप्य किमपि अवदन्ती सा ततः निर्गता। गान्धीवर्यः तां कपर्दिकां स्वीकृत्य नेत्राभ्यां स्पृष्ट्वा स्वपार्श्वे अस्थापयत्। सङ्गृहीतस्य सम्पूर्णस्य धनस्य गणनारक्षणभारं श्रेष्ठिवर्यः श्री जमनलालः निर्वहति स्म। यदा श्रेष्ठिवर्यः गणनायां लेखितुं कपर्दिकाम् अयाचत् तदा गान्धीवर्यः तां न अयच्छत्। एतं मम समीपे एव भवतु, नितराम् अमूल्यम् एतत् इति भावपूर्णस्वरेण अवदत् सः। तदा जमनलालः विहस्य अपृच्छत्, सहस्रशः रूप्यकाणां व्यवहारम् एव अहं पश्यामि। एवं स्थिते एतां कपर्दिकां मह्यं दातुं किमर्थं भवतः सङ्कोचः? किं मयि तावान् अविश्वासः इति। तदा गान्धीवर्यः अवदत्, आर्या, एषा कपर्दिका कोटिरूप्यकेभ्यः अपि अधिकतरा। यस्य समीपे कोटिशः रूप्यकाणि भवेयुः सः 1000, 2000 वा रूप्यकाणि दद्यात्। तत्र न किमपि वैशिष्ट्यं, परन्तु अस्याः वृद्धायाः समीपे तु एका एव कपर्दिका आसीत्। ताम् एव सा समर्पितवती। अतः एतस्याः समर्पणम् अपूर्वम्। तस्मात् एतां कपर्दिकां स्वसमीपे एव रक्षितुम् इच्छामि अहम् इति। सत्यम् उक्तं भवता। व्यावहारिकं मूल्यम् अत्यल्पम् अविद्यमानप्रायं वा स्यात् कपर्दिकायाः, किन्तु भावनात्मकदृष्ट्या तु एषा अनर्घा एव इति अवदत् जमनलालः।